नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य द्वात्रिंशत् कथायाः इत्युक्ते अन्तिमकथायाः विषये आलोचनां करिष्यामः। एतस्याः द्वात्रिंशत् लघुकथायाः शीर्षकस्य नाम भवति प्रभुभक्ताः सुरक्षितो भवति। अतः आयान्तु विषयारम्भं कुर्मः। एकस्मिन् वटवृक्षे कपोत कपोती च अवसताम्। कपोती कपोतम् अभणत्, भोः नाथ अधः पश्य। एकः व्याधः धनुर्बाणौ धृत्वा तस्थिवान् इत्युक्ते दण्डायमानावस्थायां वर्तते। स च व्याधः आवां मारयितुम् इच्छति। तमेव व्याधं दृष्ट्वा कपोताः क्रन्दितुम् आरेभे। कपोती अपि कपोतस्य क्रन्दनं दृष्ट्वा स्वचक्षुभ्याम् अश्रूणि न्यपातयत्। अस्मिन्नेव विपत्काले कपोतौ आकाशं दृष्ट्वा दीनस्वरेण करुणामयं प्रभुं प्रार्थयामासतुः। भोः प्रभो रक्षां कुरु इति। यदा आकाशं तौ द्वौ अपश्यतां तदा आकाशे एकं भयानकं दृश्यम् उभावपि अपश्यताम्। आकाशे एकः श्येनः उड्डयते। स च श्येनः कपोतदम्पती मारयितुम् उद्युक्तः अस्ति। अत्र वृक्षस्याधः व्याधः मारयितुम् उद्युक्तः। वृक्षस्योपरि श्येनः लङ्घितुमग्रेसरो भवति। अस्मिन्नेव विपत्समये केवलं प्रभुः एव रक्षकः भवति। परन्तु ईश्वरस्य लीला अत्यन्तं विचित्रा भवति। हठादेव वृक्षात् एकः सर्पः समागत्य व्याधम् अदंसत्। तस्य सर्पस्य दंशनेन व्याधस्य बाणः लक्ष्यभ्रष्टोऽभूत्। किन्तु व्याधस्य बाणः कपोतदम्पत्योः परिवर्ते श्येनस्य शरीरं भिन्नवान्। येन श्येनः तत्क्षणे एव मृत्युमाप्नोत्। व्याधोपि
तत्समये सर्पदंशनेन मृत्युमागात् प्रभुभक्तो कपोतदंपती मृत्युमुखात् रक्ष्याम् अवाप्नुतां शिक्षा। तस्माज्जीवने यदि विपद्दायाति तदा भयमकृत्वा प्रभुं स्मरेत्। अतः यः प्रभुभक्तः भवति स सर्वदा सुरक्षितो भवति इत्यत्र नास्ति संशयलेशः इति। अद्य एतावत् पर्यन्तं 32 लघुकथायाः विषये वयं ज्ञातवन्तः। श्वः आरभ्य कमपि एकं भिन्नं विषयम् आरम्भं करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।